സൂര്യം സുന്ദരലോകനമൃതം വേദാന്തസാരം ശിവം ജ്ഞാനം ബ്രഹ്മമയം സുരേഷോകേക ചിത്രം സ്വയം ഇന്ദ്രാദിത്യരാധിപംരഗുരു ത്രൈലോക്യചൂടാമണിം വിഷ്ണുബ്രഹശിവസ്വരുപഹൃദയം वन्दे सदाभास्करन् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् देवतैश्च समागम्य द्रष्टुमभ्यागतो उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षेयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोह्येश तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् पातिकवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदकालो यमः पितरो वसवसाध्या यश्विनो मरुतो मनुः वायुर्वन्नि प्रजाप्राणा ऋतुकर्ता प्रभाकर आदित्यः सविता सूर्य खगपूषा गभस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकर हरिदश सहस्रार्चि सप्तसप्तर्मरीचिमान् तिनिजोन्मदन शम्भो त्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भशिशिर तपनो भास्करो रविः अग्निगर्भोऽदिते पुत्र शङ्खशिशिरनाशना व्योमनादस्तमो भेति ऋग्यजुस्सामपारका घनवृष्टिरपां मित्रो विन्ध्यविधि आतपी आतपीमण्डली मृत्यु पिङ्गल सर्वदापना कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावना तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमग्नाय शत्रुघ्नाया मिदात्मने कृतज्ञाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वन्दये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति पूतेषु परिनिष्ठिता एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वैः शरविप्रभुः येन मापत्सु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वै देवदेवं जगत्पतिम् एतत्र गुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं हनिष्यसि एवमुक्त्वा तदागस्त्यो जगामजयतागतम् एतत् श्रुत्वा महातेज अभवत् तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजन्यशुचिर्भूत्वा धनुराधाय वीर्यमान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य भवत् अधरविरवधन्यरीक्ष रामं मुदितमना परमं प्रहृष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमद्य गतो भजस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन् नित्यम् अक्षेयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदकालो यमसोमोह्यपाम्पतिः पितरो वसव साध्या यश्विनो मरुतो मनुः वायुर्वन्निप्रजाप्राणा ऋतुकर्ता प्रपाकर आदित्यः सविता सूर्य खगपूषा सुवर्णसदृशो भानो हिरण्यरेता दिवाकर सप्त सप्तसप्तर्मरीचिमान् तिनिजोन्मदन शम्भो त्वष्टा मार्ताण्डां शुमान् हिरण्यगर्भशिशिर तपनो भास्करो रविः अग्निगर्भोऽदिते पुत्र शङ्खशिशिरनाशन व्योमनादस्तमो भेति ऋग्यजुस्सामपारका खनवृष्टिरपां मित्रो प्लवङ्गमा आतपी मण्डली मृत्युः पिङ्गलस्सर्वतापना कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावना तेजसामपि तेजस्वे द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हजश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमूज्ञाय हिमग्नाय शत्रुघ्नाया ृतज्ञायदेवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वन्दये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति पूदेशु परिनिष्ठिता एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वैष रविप्रभुः येनमापत्सु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं हनिष्यसि एवमुक्त्वा तदागस्त्यो जगामजयतागतम् एतत् महातेज नष्टशोको तदा धारयामास सुप्रीतो राघवप्रेतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अधरबिरवधन्यरीक्ष मुदितमना परमं प्रहुष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमद्य भजस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणं। उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षेयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेश तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो यमसो यमसोमोह्यपाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वन्नि प्रजाप्राणा ऋतुकर्ता प्रभाकर आदित्यः सविता सूर्य खगपूषा गबस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकर हरिदश सहस्रार्चि सप्तसप्तर्मरीचिमान् तिजोन्मदन शम्भो त्वष्टा मार्ताण्डां शुमान् हिरण्यगर्भशिशिर तपनो भास्करो रविः अग्निगर्भोऽदिते पुत्र शङ्खशिशिरनाशन व्योमनादस्तमो भेति ऋग्यजुस्सामपारका खनवृष्टिरपां मित्रो विन्द्यवीधि प्लवङ्गमा आतपी मण्डली मृत्युः पिङ्गलस्सर्वपना कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावना तेजसामपि तेजस्वे द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हद्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमूज्ञाय हिमग्नाय शत्रुघ्नायामिदात्मने कृतज्ञाय देवाय ज्योतिषाम्पतये नमः तप्तचामी तप्तचामीकराभाय वन्दये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रवहे लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति पूतेषु परिनिष्ठिता एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वैष रविप्रभुः येनमापत्सु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वै न एकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं हनिष्यसि एवमुक्त्वा तदागस्त्यो जगामजयतागतम् एतत् श्रुत्वा महातेज नष्टशोकोऽभवत् तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अधरबिरवधन्यरीक्ष मुदितमना परमं प्रहुष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमत्य गतो